सर्वेभ्यः अष्टाध्यायीकक्षार्थं स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः सां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भित्तं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. So today we'll first do the revision of the previous pada. सप्तमाध्याये तृतीयः पादः. Those who would like to chant the third pada, kindly raise your hands. मुत्तुलक्ष्मी भगिनी. राम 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 पूर्णं कण्ठस्थीकृतं वा? हाँ पूर्णं कण्ठस्थीकृतम्। द्वितीयपादस्य अवशिष्टमपि कण्ठस्थीकृतं वा? द्वितीयपादम् अपि कण्ठस्थीकृतम्। प्रारब्धः। देविकाशिंशपादित्यवाड्दीर्घसत्रश्रेयसामात् केकयमित्रयो प्रलयानां यादेर्यः मित्रयुः प्रलयानां यादेर केकयमित्रयुः प्रलयानां यादेर्यः प्रलयानाय ओ मित्रयुः प्रलयानां यादे केकयमित्रयुः प्रलयानां यादेर्यः नैवाभ्यां पदान्ताभ्यां पूर्वस्य तुताभ्याम् ऐच द्वारादीनां च निग्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च श्वादेर्ञि पदान्तस्यान्यतरस्याम् उत्तरपदस्य च अवयवादृतोः सुसर्वार्धाज्जनपदस्य दिशो मद्राणां प्राचां ग्रामनगराणां संख्याया संवत्सरसंख्यस्य च वर्षस्या भविष्यति प्रमाणान्तस्या संज्ञा शाणयोः प्रमाणान्तस्या संज्ञाशाणयोः जे प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च। धन्यवादाः। श्रीकृति। अस्तु महोदय। कुत्रतः? कुतः कुत्रतः इति नास्ति, कुतः 21। देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य च नञ् शुचीश्वरक्षेत्रज्ञ कुशलनिपुणानां पुनः नञ्शुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेण हनस्तोचिण्णलोः अतो युक्चिण्कृतोः आतो युक्चिण्कृतोः नेदात्तोपदेशस्य
नोदात्तोपदेशस्य मान्तस्यानाचमेः जनिवध्योश्च अर्तिह्रीव्लीरीक्लीनीक्ष्मीयीतां क्ष्मीया पुनः पुनः अर्तिह्रीव्लीरीक्ष्मीयातां ईक्ष्मायात् क्ष्माय्यातां पुङ्नौ पुनः अर्तिह्री इति नास्ति अर्तिह्रीव्लीरीक्ष्माय्यातां पुङ्नौ शाच्छासाह्वाव्यावेपाङ्युक वो विभु वेपाञ्युक् वेपाङ्युक पुनः वो विधु शाच्छासाह्वाव्यावेपाङ्युक वो विधूननेजुक लीलोर्नुग्लुक् एकवारं वदति वा महोदय लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने भियो हेतुभयेषु अस्तु धन्यवादः नारायण महोदय वयं एतत्पर्यन्तमेव पठितवन्तः एवं वा अस्तु अपराजिता स्थायो वः शतेरगतौ तः रुहः पुण्यतरस्यां प्रत्ययस्थात्कात् पूर्वस्यात इदाप्यसुपः नयासयोः उदीचामातस्थाने यकपूर्वायाः भस्त्रैषा राज्ञाद्वास्वानैः पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इसुसुक्तान्तात्कः चजोः कुङ्घिण्यतोः ञङ्क्वादीनां च होहन्तेर्निन्नेषु होहन्तेर्निन्नेषु अभ्यासाच्च हेरचनि संलिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ धन्यवादः अपराजिता have you memorized Mahodaya, I'm almost about to finish the second para. second one okay धन्यवादः अरुण कुमार महोदय भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ शक्यार्थे शदे यज्ञाङ्गे भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ ओकौ चखे न्या आवश्यके यजयाजरुच प्रवचश्च वचो शब्दसंज्ञायां प्रयोजनियोजौ शक्यार्थे भोज्यं भक्ष्ये घोर्लोपो लेटिवा ओतशनि सस्याचि लुग्वा दुह दिह लिह गुहाम् आत्मने पदे दन्त्ये क्षमामष्टानां दीर्घश्यनि ष्ठिवुक्लमुचमान् श्रुति
क्रमः परस्मैपदेषु इषु गमीयमाञ्चः पाघ्राध्मास्थां नादादृश्यर्ति सर्ति शतसदां पिबजिघ्रदमतिष्ठमनयच्छ पश्यर्च धौषीयसीदाः ज्ञाजनोर्जा वादीनां ह्रस्वः मीनाते निगमे। अनु धन्यवादः महोदय, सम्यक् उक्तम्। नेक्स्ट् श्रीविद्या। मितेर्गुणः मीनाते जुषि च ओके मीनातेर्निगमे मितेर्गुणः जुषि च सार्वधातुकार्धधातुकयोः जाग्रो विच्छिन्नलिङ्गित्सु पुगन्तलघुपदस्य च नाभ्यस्ताचिपिति सार्वधातुके पुनः पुनः भूसुवोऽस्ति नाभ्यस्ताचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति नाभ्यस्तस्याचिपिति सार्वधातुके भूसुवोऽस्नि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा गुणो प्रत्ये तृणहैं ब्रुवईत् यङो वा तुरुस्तु शम्यमः सार्वधातुके अस्ति सिचो प्रत्ये बहुलं छन्दसि रुदश्च पञ्चभ्यः अड्गार्ग्यगालवयोः अतः सर्वेषाम् अतो दीर्घो यङि सुपि च बहुवचने झल्येत् ओसि च आङि चापः सम्बुद्धौ च ह्रस्वः। अलं धन्यवादः, सम्यक् उक्तं, वेल् रिसैटेड्। हैव यू मेमोराइज्ड द एंटायर पादा? Yeah. Okay, very good. I will ask it between tomorrow. Tomorrow is next class. Okay. Okay. Thank you. रामकृष्ण शास्त्री महोदय। नमस्काराः। नमस्कारः। अतो दीर्घो यिनि सुपि च बहुवचने झल्येतु ओसि च आङि चापः आङि चापः सम्बुद्धौ च अम्बार्धनद्यो ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतोङि सर्वनामस्थालयोः घेर्ङिति आण्नद्याः याडापः सर्वनाम्नस्याढ्रस्वश्च विभाषा द्वितीया तृतीयाभ्यां ङेरां नद्यां नेभ्यः इदुद्भ्याम् औतु अत्यघेः आङोना स्त्रियां देविका देव so it's not I'm not seeing the bottom one. I have scrolled to the maximum. Now is it visible? Now I am listening. देविका देवता स्फायो भुजमीनाते रतो दीर्घो विंशतिः देविका देवता स्फायो भुजमीनाते रतो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। सम्यक् उक्तं। नेक्स्ट पद्मावती सुंदरम्। अत श्रूयते महोदय? अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। देविका शिंशुपादित्यवा दीर्घसत्रश्रेयसामात् केकया मित्रयु प्रलयानं केकयमित्रयु प्रलयानां यदेर्यः दीर्घः नास्ति, मित्रयु प्रलय केकयमित्रयु प्रलयानां यदेर्यः। एकनिमिषम्। नैवाभ्यां पदान्ताभ्यां पूर्वैतु ताभ्यामैच द्वारादीनाम् अनन्तरं द्वारा न्यग्रोजस्य स केवलस्य
न कर्मव्यतिहारे स्वागतादीनाञ्च स्वादेरिनि पदान्तस्यान्यतरस्याम् उत्तरपदस्य च अत्र च नास्ति पूर्वम् उक्तवान् वदामि वा उत्तरपदस्य च अवयवादृतो तु सर्वार्धा जनपदस्य दिशो मद्राणां प्राचां ग्रामनगरान् दिशो मद्राणां संख्याय क्षम्यतां कमपि भव दिशो मद्राणां प्राचां ग्रामनगराणां संख्यायाः संवत्सरसंख्यस्य च वर्षस्य भविष्यति परिमाणान्तस्य संज्ञाषाणयोः जे पृष्ठप्रधानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनाञ्च देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घच्च वरुणस्य धन्यवादः दीर्घ अलमलम् धन्यवादः धन्यवादः गोदावरी देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् आर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य क्षम्यताम् आर्धात् परिमाणस्य पूर्वस्य अस्तु अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहनस्य ढे तत्प्रत्ययस्य च नयःशुचीश्वरक्षेत्रज्ञकुशल नयःशुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेन हनस्तोचिन्नलोः आतो युक्चिन्कृतोः नोदात्तोपदेशस्य मान्तस्यानाचमेः जनिवध्योश्च अर्तिह्रीव्लीरीक्नूयीक्ष्मायातां पुक्नौ शाच्छासाह्वाव्यावेपां युक् वो विधूनने जुक् लीलोर्नुक्लुकामन्यतरस्यां स्नेहविपातने भियो हेतुभयेषुक् स्थायो वः शरदेरगतौ तः गृहः पोंस्तरस्याम् अलमलम् धन्यवादः सम्यक् उक्तं सोनिया भगिनी नमस्कारः योगः नमस्कारः नयासयो प्रत्ययस्थात् कात् पूर्वस्यात इदाप्यसुपः नयासयोः उदीचामातस्थाने पूर्वायाः फस्त्रैर्साजान्याद्वास्वानान्यपूर्वानान्नपि अभाषितपुंस्काच्च आदाचार्याणां ठास्येकः इसुसुक्तान्ताकः तात्कः जजोः कुखिन्यतोः न्यङ्क्वादीनाञ्च होहन्तेर्निञ्ञेषु this is ho is okay निञ्ञेषु निञ्ञेषु अभ्यासाच्च हेरच्चनि संलितोर्जेः विभाषाचेः नक्वादेः अचिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः धन्यवादः धन्यवाद Anyone else who would like to chant? Kindly raise your hand. Anyone else? Tripura Sundari Bhagini, would you like to chant? हरि ओम Hari Om. भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे
वचेर्गतौ ओक उचके न्य आवश्यके यज याच रुच प्रवर्चर्चश्च वचो शब्द संज्ञाया प्रवचर्चश्च पुनः यच यचया याच रुच यजयात् प्रवर्चर्चश्च प्रवचर्चश्च प्रवर्चर्चश्च इति नास्ति यजयाच रुच प्रवचर्चश्च प्रवचर्चश्च पुनः यज यजराज रुच यजयाच याच यजयाच रुच प्रवचर्चश्च सम्यक् वा you are telling pravarchachcha. It is not pravarchachcha. Pravachachcha. प्रवचर्चश्च Pravachachcha. Pravachachcha. प्रवचर्चश्च हाँ यच पुनः यजयाच यजयाज रुच प्रवचर्चश्च इदानीं सम्यक् वचो शब्द संज्ञायां प्रयोज्य नियोज्यौ शाक्यर्थे शक्यार्थे प्रयोज्य नियोज्यौ शक्यार्थे भोज्यं भक्ष्ये घोर्लोपो लेटिवा ओतश्यनि क्वस्याचि लुग्व सत्याचि दुह स्याचि कस्याचि लुग्व दुह दिह लिह गुहामात्मनेपदे दन्त्ये शमामष्ठानां दीर्घशनि ष्टु क्लमु चमांशिति ष्टिवु क्लमु चमांशिति ष्टिवु क्लमु चमांशिति क्रम परस्मैपदेषु ईषु गमियमां च पाघ्राध्मास्थाम्नाधान् दर्शर्ति सर्ति शदसदां पिबजिग्रधमदिष्टमनयच्च पश्चर्च धौषीयसीदाः न्या जनोर्जा व्यधा व्याधीनां ह्रस्वः मीनातेर्निगमे मिधेर्गुणः धन्यवादः सम्पूर्णं भगिनि नमस्कारः महोदय नमस्कारः भगिनि मिधेर्गुणः जुसि च सार्वधातुकार्धधातुकयोः जाग्रो विचिन्न लिङ्सु जाग्रो विचिन्नल् पुनः वदतु महोदय जाग्रो विचिन्नल् जाग्रो विचिन्नल्लित्सु विचिन्नल् जाग्रो विचिन्नल् लित्सु पुनः जाग्रो विचिन्नल्लित्सु अस्तु पुगन्तलघुपदस्य च लघूपधस्य च पुगन्तलघूपदस्य च नाभ्यस्तस्याचि पिति सार्वधातुके भूसुओस्तिङि उत्थो वृद्धिर्लुखी हलि ऊर्णोतेर्विभाषा गुणो पृक्ते अग्रे तृणः इं भ्रुव ईट् यङोव तुरस्तु संयम महोदय तुरस्तु संयमः सार्वधातुके it is not tu rastu, it is tu rustu. तुरुस्तु संयमः सार्वधातुके क्षम्यतां
तुरुस्तु संयम सार्वधातुके अस्ति सिचो पृक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः अङ्गकार्यकालवयोः अधः सर्वेषाम् अथो Adgargya, Adgargya. महोदय It is not Anga, it is Adgargya. ओ अड्गार्ग्यकालवयोः अधः सर्वेषाम् अथो धन्यवादः। दीर्घो धन्यवादः महोदय धन्यवादाः। सम्यक् उक्तं। क्षम्यतां महोदय चिन्ता नास्ति, चिन्ता नास्ति। चित्रा भगिनी। नमस्कारः महोदय। नमस्कारः। अहं न आगतवती गत त्रयः सप्ताहे अहं न आगतवती। अभ्यासः अधिकं नास्ति, अहं प्रयत्नं करोमि महोदय। चिन्ता नास्ति। अतः सर्वेषाम् अतो दीर्घो यनि सुपि च बहुवचने झल्येत् ओसि च आङि चापः सम्बुद्धौ च अम्बार्तनद्योर्ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतो निसर्वनामस्थानयोः घेर्निति आन्नद्याः याडापः सर्वनाम्नस्याड्रस्वश्च सर्वनाम्नस्याड्रस्वश्च विभाषा द्वितीया तृतीयाभ्याम् ङेराम् नद्याम्नेभ्यः विदुद्भ्याम् औत् अच्छघेः आङो नास्त्रियाम् देविका देवतास्पायो भुजमीनाते मीनाते रथो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। सम्यक् उक्तं। धन्यवादाः। धन्यवादः। Anyone else who would like to chant? Anyone else who would like to chant? Kindly raise your hand. Lanka Suryakantam भगिनी। महोदय दृष्ट्वा पठितुं शक्नोमि महोदय। दृष्ट्वा पठतु, चिन्ता नास्ति। देविका शिंशपादिच्य वाङ् दीर्घसत्रस्य देविका शिंशपादिच्य वाङ् दीर्घ देविका शिंशपादिच्य वाड् दीर्घसत्रशिरेयसात्मातु केकयमित्रयुक्प्रलयानां व्याधेर्यः न ज्याभ्यां पदान्ताभ्यां पूर्वोतुताभ्यामोच्च द्वारादीनां च न्यक्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च स्वादेरिणि पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवाद्रुतोः सुसर्वार्थजनपदस्य दिशोमद्राणां प्राचां ग्रामनगराणां संख्यायाः संवत्सरसंख्यस्य च वर्षस्य भविष्यति परिमाणान्तस्य संज्ञासानयोः जे प्रोष्ठपदानां वृद्धगसित्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च। धन्यवादाः। नेक्स्ट प्रसन्ना भगिनी। नमस्कार महोदय। नमस्कार। देवता द्वन्द्वे च नेन्द्रस्य परस्य दीर्घा च वरुणस्य प्राचां नगरान्ते
जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्थात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ठे तत्प्रत्ययस्य च नैसुशीश्वर क्षेत्रज्ञ कुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेण हनस्थो चिन्नलोः अतो युक्चिन् कृतोः नोदातोपदेश आतो युक्चिन् कृतोः नोदातोपदेशस्य मान्तस्यानाचमेः जनीवद्योश्च अति हि व्ली री क्नूयि क्ष्मायातां पुङ्नौ शाच्चा साह्वा व्यावेपा युक् वो विथु ननेजुक् लीलो नुग्लुका वन्यतरस्यां स्नेह विपातने फियो हेतु फयेषुक् स्पायो वह धन्यवादः। शदैरगतौतः धन्यवादः महोदय। धन्यवादः, सम्यक् उक्तं। नेक्स्ट् अनुराधा भगिनी। अनुराधा भगिनी, can you unmute? अनुराधा भगिनी। Okay, भारती भगिनी। स्फायो वः शदैरगतौ तः रोहः पोन्यतरस्यां प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः नायासयोः उदीचामातस्थाने यकपूर्वायाः भस्त्रेषा जाग्नाद्वास्वानै पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इषु सुक्तान्तात् कः चजोः न्यङ्क्वादीनां च होहन्ते ऋणिन्नेषु अभ्यासाच्च हेरचनि संलिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे धन्यवादः भगिनी। धन्यवादः। धन्यवादः, सम्यक् उक्तं। शारदा भगिनी 61। नमस्कारः महोदय। भुजन्युजौ पाण्युपतापयोः प्रयाजानुयुजौ यज्ञाङ्गे प्रयाजानुयाजो यज्ञाङ्गे वञ्चेत् गतौ वोकबुचहके ञै आवश्यके यजया च रुच प्रवचश्च वचो शब्दसंज्ञायां प्रयोजनियोज्यौ शक्यार्थे भोज्यं भक्ष्यै घोर्लोपो लेटि वा वोतस्यनि त्यस्याचि लुप्त्वा सस्याचि Kakarah also should be heard. Sasyachi. तस्याचि Not tas. Kaka. Sasyachi. ककारः अनन्तरं तकारः खलु? तकारः नास्ति। ककारः अनन्तरं सकारः। सस्याचि लुप्त्वा दुह लिह गुहामात्मनेपदे दन्त्ये क्षमागुष्टानां दीर्घशनि क्षमामष्टानां दीर्घशनि स्ट्विक्लु मुचमांशिति क्रमः परस्मैपदेषु इषु गमयिमां छः इषु गमयमां छः the last sorry sir, I cannot read that one. Just see it as two letters, pair of letters. Aghra khma stha mna da nu drusya
अर्तिस सर्तिशदम सदां पिब जिघ्र घम तिष्ठ मन यच्छ पश्य पश्यच्च कौशीय सीदाः. That's it. So you have to practice. That's it. Okay. So see it as pair of letters. Say Pagra, Dhamastha, Nadan, Drishyarti, Sarti, Shadasadam, Pibajighra, Dhamatishtha, Manayacha, Pashyacha, Kaushiya, Sida. Pair of letters or group of letters or whatever you want. Okay, next. ज्ञाजनोज्ज ण्वादीनां ह्रस्वः मीनाते निगमे मिदेर्गुणः जुसि च सार्वधातुकार्थधातुकयोः. Alam begin. Alam. धन्यवादाः. धन्यवादः. जानकी राजाराम भगिनी. नमस्ते महोदय. मिदेर्गुणः जुसि च सार्वधातुकार्धधातुकयोः जाग्रो विच्छिन्नलिङ्गत्सु पुगन्तलघुपधस्य जाग्रो विच्छिन्नलिङ्गत्सु विचिन्नल् sorry विचिन्नल् okay जाग्रो विच्छिन्नलिङ्गत्सु नल् जाग्रो विच्छिन्नल् पुगन्तलघुपधस्य च नाभ्यतस्याचिपिति सार्वधातुके भूसुवोर्स्तिनि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा गुणो प्रत्ये तृणः इम् ब्रुव ईट यङो वा तुरुस्तुषम्यम सार्वधातुके अस्ति सिचो प्रत्ये बहुलं छन्दसि रुदश्च पञ्चभ्यः अंगार्घ्यगालवयोः अड्गार्घ्य क्षम्यतां महोदय. अड्गार्घ्यगालवयोः अधः सर्वेषाम् अतो दीर्घो यनि सुपि च बहुवचने झल्येत्. Alam. Okay. धन्यवाद. Anyone else would like to chat? मोघ पठयितुं शक्यते वा? कोऽपि सिद्धः अस्ति वा? नहीं पाठयितुं शक्यते. विहान अस्ति. कः सिद्धः अस्ति? विहान अस्ति. विहान अस्ति. भवतां ध्वनिः न श्रूयते. दृश्यते वा? स्क्रीन् दृश्यते वा? न दृश्यते. अधुना दृश्यते. अथ सप्तमाध्याये चतुर्थः पादः. अथ सप्तमाध्याये चतुर्थः पादः. अथ सप्तमाध्याये चतुर्थः पादः. नौचङ्युपधायाः ह्रस्वः नाग्लोपि शास्वृदिताम् भ्राजभासभाषदीप जीवमीलपीडामन्यतरस्याम् लोपः पिबतेः
ईचाभ्यासस्य ईचाभ्यासस्य तिष्ठतेरित् तिष्ठतेरित् जिघ्रतेर्वा जिघ्रतेर्वा उर्ऋत् उर्ऋत् नित्यं छन्दसि नित्यं छन्दसि दयतेर्दिगिलिटि दयतेर्दिगिलिटि ऋतश्च संयोगादेर्गुणः ऋतश्च संयोगादेर्गुणः ऋच्छत्र्युताम् ऋच्छत्तिरुताम् श्रुदृप्रां ह्रस्वो वा श्रुद्रप्रां ह्रस्वो वा केणः न कपि न कपि आपोऽन्यतरस्याम् ऋदृशोऽङि गुणः अस्य ते स्तुक् श्वयतेरः पतः पुम् वच शीङः सार्वधातुके गुणः शीङः सार्वधातुके गुणः अयं इ ङिति अयङिति उपसर्गाद् उपसर्गाद् ह्रस्व एतेर्लिङि अकृत् सार्वधातुकयोर्दीर्घः च्वौ च रीङृतः रिङ्क्षयग्लिङ्क्षु रिङ्क्षयग्लिङ्क्षु गुणोर्तिसंयोगाद्योः यङि च ईघ्राध्मोः पुनः अस्य च्वौ क्यचि च उत्तमम् अशनायोदन् एकनिमिषम् तत्र अशनायोदन्य धनायाः बुभुक्षा पिपासा गर्धेषु अशनायोदन्य पुनः वदतु अशनायोदन्य धनाया बुभुक्षा पिपासा गर्धेषु
धनाय बुभुक्षा पिपासा गर्धेषु धनाय बुभुक्षा पिपासा गर्धेषु छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य दुरस्युर्द्रविणस्युर् वृषण्यति अश्वाघस्यात् देवसुम्नयोर्यजुषि काठके कव्यध्वरपृतनस्यर्चि लोपः द्यतिष्यति मा स्थामित्तिकिति शाच्छोरन्यतरस्यां दधातेर्हिः जहातेश्चक्त्वि विभाषा छन्दसि सुधित वसुधित नेमधित धिष्वधिषीय च दोदद्घोः अच उपसर्गात् तः अपोभि सस्यार्धधातुके तासस्त्योर्लोपः So is Sneha available or she is not? Sneha is not there. Okay. Richa haeti वर्णयोर्दीधिवेव्योः तत्र इकारः इ आ इ तद् भिन्नम् इ भिन्नं या इ तत्र भिन्नं तत्र भिन्नतया उच्चारणं कर्तव्यम् इ मीन्स् या इचु यशानां तालु तो या वर्णस्य उच्चारणस्थानं किं तदपि तालु एव इचु या शान परन्तु so it's a minute difference. We have to keep it very clear there. It should not sound like hrasva ikara. That is one. So that is the second one. I will just see if I can play the sound. Amogha, how to play the sound? Play, I will. New share. New share. Share sound.
दक्षिणतः अस्तु इदानीम् अहं करोमि एकनिमिषम् यी वर्णयोर्दीधिवेव्योः सनिमीमाघुरभलभशकप यी वर्णयोर्दीधिवेव्योः सनिमीमाघुरभ यी वर्णयोर्दीधिवेव्यो यी वर्णयोर्दीधिवेव्यो यी वर्णयोर्दीधिवेव्योः सनिमीमाघुरभलभशकपतपदा. So all of you understood that thing, that yakara should be there. E varnayor didhivevyoh. ये वर्णयोर्दीधिवेव्योः ये वर्णयोर्दीधिवेव्योः सनिमीमाघुरभलभ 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 शकपदपदामचैस् शकपतपदामच इस् शकपतपदामच इस् आप्न्यप्यधामीत् आप्न्यप्यर्धामीत् आप्न्यप्यर्धामीत् दम्भ इच्छ दम्भ इच्च दम्भ इच्च मुचो कर्मकस्य गुणो वा मुचो कर्मकस्य गुणो वा मुचो कर्मकस्य गुणो वा अत्र लोपोऽभ्यासस्य अत्र लोपोऽभ्यासस्य अत्र लोपोऽभ्यासस्य ह्रस्वः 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 हलादिशेषः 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 शर्पूर्वाः खयः शर्पूर्वाः खयः शर्पूर्वाः खयः कुहोश्चुः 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 न कवतेर्यङि न कवतेर्यङि न कवतेर्यङि कृशेश्छन्दसि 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 दाधर्ति दद्धर्ति दद्धर्षि दाधर्ति दर्धर्ति दर्धर्षि दाधर्ति दर्धर्ति दर्धर्षि बोभूतु ते तिक्ते बो भूतु ते तिक्ते बो भूतु ते तिक्ते अलर्ष्यापनीफणत् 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 संसनिष्यदत्करिकृत् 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 कनिक्रदत् संसनिष्यदत्करिकृत् कनिक्रदत् संसनिष्यदत्करिकृत् करिक्रदत् कनिक्रदत् संसनिष्यत्कनिकृत् कनिक्रदत् संसनिष्यतल संसनिष्यदत् संसनिष्यदत्कनिकृत् कनिक्रदत् संसनिष्यदत्. What are you telling, Vihan? Just focus on what is there in front of you. Samsanishyadat karikrat. संसनिष्यदत् करिकृत् संसनिष्यदत् करिकृत् कनिक्रदत् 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 संसनिष्यदत् करिकृत् कनिक्रदत् संसनिष्यदत् करिकृत् कनिक्रदत् संसनिष्यदत् करिकृत् कनिक्रदत् भरिभ्रत् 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 दविध्वतः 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 दविद्युतत्तरित्रतः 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 सरीसृपतं वरीवृजत् सरीसृपतं वरीवृजत् सरीसृपतं वरीव्रजत्
मर्मृज्यागनीगन्तीति च मर्मृज्यागनीगन्तीति च मर्मृज्यागनीगन्तीति च उरत् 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 द्युतिस्वाप्योस्वम्प्रसारणम् द्युतिस्वाप्योः सम्प्रसारणम् यथोलिटि व्यथोलिटि दीर्घ इणः किति दीर्घ इणः किति अत आदेः अत आदेः तस्मान्नुड् द्विहलः तस्मान्नुद्विहलः अश्नोतेश्च अश्नोतेश्च भवतेरः भवतेरः ससुवेति निगमे ससुवेति निगमे निजान्त्रयाणां गुणश्लौ निजान्त्रयाणां गुणश्लौ भ्रियामित् भृण्यामित् अर्तिपिपर्त्योश्च अर्तिपिपर्त्योश्च बहुलं छन्दसि बहुलं छन्दसि संयतः संयतः ओः पुयञ्ज्यपरे ओः पुयञ्ज्यपरे स्रवति शृणोति द्रवति प्रवति स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीना वा प्लवति च्यवतीनां वा गुणोऽयं लुकोः गुणोऽयं लुकोः दीर्घोकितः दीर्घोकितः निग्वञ्चुस्रंसु ध्वंसु भ्रंसु निग्वञ्चुस्रंसु ध्वंसु भ्रंसु निग्वञ्चुस्रंसु ध्वंसु भ्रंसु कंसपतपदस्कन्दाम् कसपतपदस्कन्दाम् नुगतोऽनुनासिकान्तस्य नुगतोऽनुनासिकान्तस्य जपजभदः दशभञ्जपशाञ्च जपजभदः दशभञ्जपशाञ्च चरफलोश्च उत्परस्यातः ति च रीगृदुपधस्य च रीगृधुपधस्य च रुग्रिकौ च लुकि रुग्रिकौ च लुकि ऋतश्च सन्वल्लघुनि चङ्परेण ग्लोपे सन्वल्लघुनि चङ्परेण ग्लोपे दीर्घो लघोः अतस्मृदृत्वरप्रथ अत्स्मृदृत्वरप्रथ म्रदस्त्रिस्पृशाम् म्रदस्त्रिस्पशाम्
तत्र स्त्रीस्पशाम् इति केचन पुस्तकेषु अस्ति स्त्रीस्पशाम् अस्तु स्त्रीस्पशाम् स्त्रीस्पशां विभाषा वेष्टिचेष्टयोः विभाषावेष्टिचेष्ट्योः चेष्टयोः विभाषावेष्टिचेष्टयोः कंशं पश्यामः विभाषावेष्टिचेष्ट्योः ई च गणः नौ च ङिषीङश्चाच्छोश्चर्पु तो यद्यपि अत्र चेष्ट्योः इति विभाषा वेष्टिचेष्ट्योः विभाषावेष्टिचेष्ट्योः ई च गणः नौ चङि शींशाच्छोः नौ चङिषीङश्चाच्छोः नौ चङिषीङश्चाच्छोषर्पूर्वाः नौ चङिषीङश्चाच्छोषर्पूर्वाः स्रवति सप्तदश इति पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः I am extremely sorry. Today I have made lot of mistakes while teaching. My focus was not absolutely spot on. Kripaya kshamyatam. But I think Vihan has done a good job by chanting properly. So we will continue in the next class. I am very happy that all of you are attending. Please practice this. This pada is not at all difficult except for the Dadar Sutra. Balance everything is very easy. Just 4 or 5 times if we keep on practicing, we will be able to do this. Dadar Sutra is an exception. We have to do that at least 20-25 times. Then only we will be able to get that full sutra without mistake. Balance everything is easy. Don't even worry about any other sutra. Yenakara samam yamathikam Maheshwarat navayakaranam proktam Maipaninaye namaha. Sarvebhyah namaskaraha. Ram Ram Ram. Sorry for the delay also. In 5 minutes delay also happened. Dhanyawad. धन्यवाद महोदय धन्यवाद. राम राम Ram Ram. Ram Ram. ధన్యవాదములు